शरदिन्दूकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डल हारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोऽन्धरुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दूकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डल हारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोऽन्धरुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दूकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डल हारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोऽन्धरुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनान्
हारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति। विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति। विष्णुलोके महीयते।
करोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डल हारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डल हारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डल हारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति
करोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्त्रजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्त्रजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्त्रजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति
हारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डल हारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डल हारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते
स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोऽन्धरुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोऽन्धरुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोऽन्धरुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः
सर्वान् कामनावाप्नोति विष्णुलोके महीयते। स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम्। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम्। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम्। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरिता
दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परिशाम् महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां
समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जिता सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परिशाम् नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जिता सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जिता सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां
भवतीं परेशान्। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुख दैत्य विनाश दक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचन हेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशान्। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुख दैत्य विनाश दक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचन हेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशान्। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुख दैत्य विनाश दक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचन हेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। स्म
करोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलाम् चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति
करोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डल हारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणां भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोऽन्ध्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डल हारभूषाम् दिव्यायुधोर्जित सुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणां भवतीं परिशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोऽन्ध्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम् प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं